कृष्णा तुमको भी थोड़ा सा माखन देगा, लोगे? ये नटखट माखन चला रहा था, मैंने इसे मना किया और इससे माखन वापस ले ला। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। अतचैनं नित्यजातं नित्यं वा मन्यसेमृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि।